श्रीमद्रामायणे आदिकाव्ये किष्किन्धाकाण्डे 48 सर्गः। सह ताराङ्गदाभ्यां तु सहसा हनुमान् कपिः सुग्रीवेण यथोद्दिष्टं गन्तुं देशं प्रचक्रमे। स तु दूरमुपागम्य सर्वैस्तैः कपिसत्तमैः ततो विचित्य विन्ध्यस्य गुहाश्च गहनानि च पर्वताग्रनदीदुर्गान् सरांसि विपुलद्रुमान् वृक्षखण्डांश्च विविधान् पर्वतान् वनपादपान् अन्वेषमाणास्ते सर्वे वानराः सर्वतो दिशं न सीतां ददृशुर्वीराः मैथिलीं जनकात्मजाम्। ते भक्षयन्तो मूलानि फलानि विविधान्यपि अन्वेषमाणा दुर्धर्षाः न्यवसंस्तत्र तत्रः। स तु देशो दुरन्वेषः गुहागहनवान् महान् निर्जलं निर्जनं शून्यं गहनं घोरदर्शनम्। तादृशान्यप्यरण्यानि विचित्य भृशपीडिताः स देशश्च दुरन्वेष्यः गुहागहनवान् महान्। त्यक्त्वा तु तं ततो देशं सर्वे वै हरियूथपाः देशमन्यं दुराधर्षं विविशुश्चाकुतो भयाः। यत्र वन्ध्यपला वृक्षाः विपुष्पाः पर्णवर्जिताः निस्तोयाः सरितो यत्र मूलं यत्र सुदुर्लभम्। न सन्ति महिषा यत्र न मृगा न च हस्तिनः शार्दूलाः पक्षिणो वापि ये चान्ये वनगोचराः। न यत्र वृक्षानौषध्यः न वल्यो नापि वीरुधः स्निग्धपत्राः स्थले यत्र पद्मिन्यः फुल्लपङ्कजाः प्रेक्षणीयाः सुगन्धाश्च भ्रमरैश्च विवर्जिताः। कण्डुर्नाम महाभागः सत्यवादी तपोधनः महर्षिः परमामर्षि नियमैः दुष्प्रदर्शनः। तस्य तस्मिन्वने पुत्रः बालको 10 वार्षिकः प्रणष्टो जीवितान्ताय क्रुद्धस्तेन महामुनिः। तेन धर्मात्मना शप्तं कृत्स्नं तत्र महद्वनम् अशरण्यं दुराधर्षं मृगपक्षिविवर्जितम्। तस्य ते काननां तांस्तु गिरीणां कन्दराणि च प्रभवानि नदीनां च विचिन्वन्ति समाहिताः। तत्र चापि महात्मानः नापश्यन् जनकात्मजां हर्तारं रावणं वापि सुग्रीवप्रियकारिणः। ते प्रविश्यतु तं भीमं लतागुल्मसमावृतं
ददृशुः भीमकर्माणम् असुरं सुरनिर्भयम् तं दृष्ट्वा वानरा घोरं स्थितं शैलमिवासुरं गाढं परिहिताः सर्वे दृष्ट्वा तं पर्वतोपमम् सोऽपि तान् वानरान् सर्वान् नष्टाः स्थेत्यब्रवीद्बली अभ्यधावत संक्रुद्धः मुष्टिमुद्यम्य संगतम् तमापतन्तं सहसा वालिपुत्रोऽङ्गदस्तदा रावणोऽयमिति ज्ञात्वा तलेनाभिजघानः स वालिपुत्राभिहतः वक्त्रात् शोणितमुद्वमन् असुरोऽन्यपतद्भूमौ पर्यस्त इव पर्वतः ते तु तस्मिन्निरुच्छ्वासे वानराजितकाशिनः विचिन्वन् प्रायशस्तत्र सर्वं तद्गिरिगह्वरम् विचितं तु ततः कृत्वा सर्वे ते काननौकसः अन्यदेवापरं घोरं विविशुः गिरिगह्वरम् ते विचित्य पुनः खिन्नाः विनिष्पत्य समागताः एकान्ते वृक्षमूले तु निषेदुर्दीनमानसाः इति आर्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 48 सर्गः।